कल्पकगणपतिस्तोत्रम् श्रीमत्तिल्भवने सबेशसदनप्रत्यक् ककुं गोपुरा गोभागास्थितचारुसत्मवसतेर्भक्तेष्टकल्पद्रुमः नृत्तानन्दमदोत्कटो गणपतिः संरक्षताद्वोनिशं दुर्वासः प्रमुखा किलार्चिविनुतः सर्वेश्वरोऽग्रयो व्ययः श्रीमत्तिल्लवनाभिदं पुरवरं चुल्लावुकं प्राणिनाम् इत्यार्हुर्मुनयः किलेति नितरां ज्ञातुं च तत्सत्यताम् आयान्तं निशि मस्करीन्द्रमपि यो दुर्वाससं प्रीणयन् नृत्तं दर्शयति स्म नो गणपतिः कल्पोऽवतात् देवान् नृत्तदिदृक्षया पशुपतेरभ्यागतान् कामिनः शक्रादीन् स्वयमुद्वतं निजपदं वामेतरं दर्शयन् दत्त्वा तत्तदभीष्टवर्गमनिशं स्वर्गादिलोकान् विभुः निन्येयः शिवकामिनाथतनयः कुर्याच्छिवं वोन्वहम् अस्माकं पुरतश्चकास्तु भगवान् श्रीकल्पकाक्योग्रनीः गोविन्दादिसुरार्चितो अमृतरसप्राप्त्यै गजेन्द्रानः वाचं यच्छतु निश्चलां श्रियमपि स्वात्मावबोधं परं दारान् पुत्रवरां च सर्वविभवं कात्यायनीशात्मजः वन्दे कल्पककुञ्जरेन्द्रवदनं वेदोक्तिभिस्तुल्लवबोद्धेवैः पूजितपादपद्मयुगलं पाशच्छिदं प्राणिनां दन्तादीनपि षड्भुजेषु ददतं वाञ्छाप्रदत्वाप्तये स्वाभ्यर्नाश्रयिकामधेनुमुनिशं श्रीमुख्यसर्वार्थदम् औमापत्यमिमं स्तवं प्रतिदिनं प्रातर्निशं यः पठेत् श्रीमत्कल्पककुञ्जरानन कृपापाङ्गवालोकानन्तरः यं यं कामयते च तं तमखिलं प्राप्नोति निर्विघ्नतः कैवल्यं च ततात्मिने वयसि तत्सर्वार्थसिद्धिप्रदम्।